साईनाथाय। ॐ श्री साई अघोघ सन्निवासिन्ने नमः। स्वाहा साईनाथाय। ॐ श्री साई अचिन्त्य महिमने नमः। स्वाहा ॐ साईनाथाय। श्री साई अचलाय नमः। स्वाहा साईनाथाय। ॐ श्री साई अच्युताय नमः। स्वाहा साईनाथाय। ॐ श्री साई अजाय नमः। स्वाहा साईनाथाय। ॐ श्री साई अजातशत्रवे नमः। स्वाहा साईनाथाय। ॐ श्री साई अचिन्त्य निर्मरण्य चक्रलक्ष्मीनाय नमः। स्वाहा साईनाथाय। ॐ श्री साई अजन्म स्थितिनाशाय नमः। स्वाहा साईनाथाय। ॐ श्री साई अणमिदेह विभूषिताय नमः। स्वाहा साईनाथाय। ॐ श्री साई अत्युन्न दृष्टि पंडिताय निवर्तकाय नमः। स्वाहा साईनाथाय। ॐ श्री साई अतुल्य गुण महासर्पादि भक्त वत्सलाय नमः। स्वाहा साईनाथाय। ॐ श्री साई अतितीव्र तपस्तप्ताय नमः। स्वाहा साईनाथाय। ॐ श्री साई अतिनम्र स्वभावकाय नमः। स्वाहा साईनाथाय। ॐ श्री साई अन्नदान सदानिष्ठाय नमः। स्वाहा साईनाथाय। ॐ श्री साई अतिथि भुक्त शिवे भुजे नमः। स्वाहा साईनाथाय। ॐ श्री साई अदृश्य लोक संचारिणे नमः। स्वाहा साईनाथाय। ॐ श्री साई अदृष्ट पूर्वदर्शिने नमः। स्वाहा साईनाथाय। ॐ श्री साई अद्वैत वस्तु तत्त्वकाय।